अभिवादये, अहमस्मि लता। अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे। अथ प्रमुखाः वार्ताः। मुर्शिदाबाद जनपदः न्यायं प्रतीक्षते। अद्य सततं हिंसाचारैः पीडितान् जनान् सम्मिलेत् पश्चिमबंगाल राज्यपालः। महिलायोगः च कुर्यात् हिंसा दुष्प्रभावितानां क्षेत्राणां प्रवासः। अपरत्र माल्दा क्षेत्रे अपि पीडितान् कुटुम्बिजनान् सम्मिलेत् मानवाधिकारायोगदलम् अपि। वाणिज्यिककरसंघर्षमध्ये वाशिंग्टन नगरे ट्रम्प मेलोनी इत्येतयोः मिथः जातं मेलनं। संयुक्तवक्तव्ये तावत् उभाभ्यां निष्पक्ष वाणिज्यिकसहमतिविषये आशा प्रकटिता। फ्लोरिडा स्टेट यूनिवर्सिटी इत्याख्यस्य विश्वविद्यालयस्य परिसरे गोलिकावृष्टिः। जनद्वयस्य मृत्युः, 5 जनाः च व्रणिताः। तत्रत्यारक्षिबलेन संदिग्धः जनः तावत् निगडितः। उत्तराखण्डे परश्वः यावत् झञ्झावातोपलवृष्टि समेत्य अधिकवृष्टेः संभावना। राज्यापत् प्रतीकारबलेन तावत् अधिकावधानार्थं परामृष्टम्। उत्तर-पश्चिम दिग्वर्ति भारते अद्य प्रभृति वातावरणगतं कथञ्चित् परिवर्तनं पुनरपि लक्षितं स्यात्। इदानीं वार्ताः विस्तरेण। पश्चिमबंगालस्य राज्यपालः सीवी आनंद बोस इत्येषः अद्य हिंसाप्रभावितस्य मुर्शिदाबाद जनपदं सम्प्राप्य हिंसापीडितान् मिलेत्। सूचनानुसारम् असौ तत्र स्थितेः समीक्षणार्थं जनपदाधिकारिभिः समं चर्चामपि कुर्यात्। अवधेयं यत् वक्फ विधेः विरोधे पश्चिमबंगाले प्रवर्तिते हिंसाचारे गतसप्ताहे 3 जनाः मृत्युमुपगताः आसन्, अनेके च व्रणिताः जाताः आसन्। तत्रैव मुर्शिदाबाद स्थले महिलायोगदलं प्रभावितस्थलानि उपेत्य स्थितिं निरीक्ष्येत, अथ मालदा पीडितपरिवारमपि मिलेत् मानवाधिकारयोगदलम्। जगद्गुरोः रामानन्दाचार्य राजस्थान संस्कृत विश्वविद्यालयस्य 7मः दीक्षान्तसमारोहः गुरुवासरे अर्थात् गतदिने सम्पन्नः, यत्र 11 विद्यार्थिनः स्वर्णपदकैः, 14 शोधार्थिनः च PhD इति विद्यावारिध्योपाधिना विभूषितं गताः। कार्यक्रमे मुख्यातिथित्वेन लोकसभाध्यक्षः ओम बिड़ला इत्येषः, अध्यक्षत्वेन राज्यस्य राज्यपालः हरिभाऊ बागडे इत्येषः, संस्कृतशिक्षामन्त्री मदन दिलावरः अथ अन्ये अपि गणमान्याः विद्यार्थिनः च उपस्थिताः आसन्। कार्यक्रमं सम्बोधयन् कार्यक्रमस्य अध्यक्षः राज्यपालः हरिभाऊ बागडे इत्येषः कथितवान् यत् संस्कृतं न हि केवलं भाषा अपितु भारतस्य संस्कृतेः मानवमूल्यानां च जननी एषा। भारतीयज्ञानपरम्परया सर्वे लाभान्विताः इति समयानुगुणम् आवश्यकम् अस्ति। तत्रैव संस्कृतशिक्षामन्त्री मदन दिलावरः आधुनिकज्ञानविज्ञानेन समं समन्वयपुरस्सरं संस्कृताध्ययनस्य आवश्यकतां प्रकटितवान्। समारोहे जूना अखाड़ा इत्येतस्य सन्तसमूहस्य प्रमुखः स्वामी अवधेशानन्दगिरि महाराजवर्यः विद्यावाचस्पतीत्याख्येन मानदोपाधिना सम्मानितं गतः। अत्रान्तरे स्वामी अवधेशानन्दवर्यः संस्कृतग्रन्थेषु निहितस्य सनातनज्ञानस्य प्रचारपरम् आह्वानं कृतवान्। समारोहे प्रवृत्तिचन्द्र कौस्तुभ नामाख्यं पुस्तकद्वयम् अपि विमोचितं गतम्। अत्र कार्यक्रमे विश्वविद्यालयस्य कुलपतिः प्रोफेसर रामसेवक दुबे इत्येषः अतिथीनां स्वागतं समाचर्य विश्वविद्यालयस्य प्रगतिप्रतिवेदनं प्रस्तुतवान्। तावत् कुलसचिवः नरेन्द्रकुमार वर्मा इत्येषः अतिथीनां स्वागतं कृतवान्। लोकसभाध्यक्षः ओम बिड़ला इत्यसौ गौरवपूर्णायाः संस्कृतभाषायाः शाश्वतमहत्त्वं प्रतिपादितवान्। तेन जयपुरनगरे जगद्गुरु रामानन्दाचार्य राजस्थान संस्कृत विश्वविद्यालयस्य
सप्तमी दीक्षांत समारोहे उक्तं यत् संस्कृतं न केवलम् अस्माकं प्राचीनपरम्परा संवाहिका भाषा अपितु वैज्ञानिकदृष्टिकोणस्य वैचारिकस्पष्टतायाः च माध्यमभूता भाषा इति। असौ सहैव अवदत् यत् अद्यत्वे यदा भारतं योगेन आयुर्वेदेन दर्शनेन च समग्रे हि विश्वे सम्मानं समर्जयति तदा नूतनवंशक्रमः अपि संस्कृतेन सह आत्मानं संयोजयेत् इति सर्वथा आवश्यकम् अस्ति इति। आज ये विश्वविद्यालय देश के अंदर भारतीय संस्कृति की भाषा संस्कृति को और संस्कृत भाषा को देश और दुनिया में पहुंचाने का काम। संस्कृत भाषा के बारे में आप सब जानते हैं कि ये भाषा प्राचीनतम भी है, आधुनिकता का परिप्रेक्ष्य भी है और वैज्ञानिकता का भी अनुभव हम संस्कृत भाषा में करते हैं। संस्कृत भाषा से देश की नहीं दुनिया की अधिकतम भाषाओं का उद्गम स्तर अगर है तो संस्कृत भाषा है। संस्कृते साहित्ये अनूदितानां परिष्कृतानां च नाटकादीनामपि परम्परा अस्ति। आधुनिकी परम्परा अपि एषा साम्प्रतं समृद्धा जायते। अस्मदीयसहयोगिना डॉक्टर नारायण दत्तमिश्रेण एतादृशस्य एव नाटकप्रणयनस्य विषये वाराणस्याम् अनितिचरमेव रोचकः लघुसंवादः साधितः। पश्यन्तु। अद्य वयं स्मः काशी हिंदू विश्वविद्यालयस्य संस्कृतविद्याधर्मविज्ञानसङ्काये यस्य तावत् अध्यक्षः आचार्य राजारामशुक्लः तावत् अस्माभिः सह अस्ति। येन नाम विशिष्टं नाटकं लिखितमस्ति प्रियाशा इति। वस्तुतः एतत् नाम शेक्स्पियर् इत्यस्य नाटकस्य एव अनुवादकर्म अस्ति। तावत् अस्य वैशिष्ट्यं किमस्ति महोदय? वस्तुतः इदं न अनुवादकार्यं। शेक्स्पियर् विरचित मर्चेण्ट् आफ् वेनिस् इति नाटकस्य कथानकमाश्रित्य स्वतन्त्रं संस्कृतनाटकमस्ति। अस्य विशेषता अस्ति अत्र भारतीया या नाट्यपरम्परा अस्ति तदनुसारेण नान्दीवाक्यं, सूत्रधारः, नटी, भरतवाक्यं, विश्वकम्भकाः इत्यादीनां प्रयोगं कृत्वा नाटकं रचितमस्ति। अन्या विशेषता अस्ति यत् मूलनाटके यानि पात्राणि सन्ति तेषां संस्कृतिनाम्नां पात्राणां नाम्नां संस्कृतीकरणं तत् स्वभावानुसारेण कृतमस्ति। नाम यथा तत्र उदाहरणं यथा अस्य नाटकस्य नायिका अस्ति पोर्शिया, तस्य अनुवादः प्रियाशा इति कृतं। खलनायकः शायलाक् अस्ति, तस्य शून्यालोकः इति अनुवादः कृतः, तस्य स्वभावानुसारी अनुवादः। बिसोनियो विष्णुमयः, एन्तोनियो इन्दुमयः, बिल्लोरियो बिल्लोप्रियः, एवं रीत्या तत्तत् चरितानुगुणानि गुणं नामकरणं कृतमस्ति। अयमपि एकः अस्य विशेषः अस्ति। इदं नाटकं सर्वैः बहु प्रशंसितमस्ति। उत्तरप्रदेशसंस्कृतसंस्थानेन पुरस्कृतमपि इदं नाटकं। प्रियाशा अस्य नाम अस्ति। तत्र नायिकायाः नाम्नः उपरि इदं नाम स्थापितमस्ति। महोदय, नाम 3-4 वाक्यैः अत्र नाम कथानकस्य यदि सन्दर्भः अस्मदीयदर्शकेभ्यः यदि दीयेत। मूलनाटके दुःखान्तता अस्ति, परन्तु अस्माकं ट्रेजेडी इत्युच्यते। अस्माकं शास्त्रदृष्ट्या इदं सुखान्तता अपेक्षिता इति कृत्वा अस्माभिः किञ्चित् योजनं कृतमस्ति। अस्य विष्णुमयस्य विवाहः कयाचित् निर्धनकन्यकया सह अनेन शून्यालोकेन कारितः अस्ति। तेन माध्यमेन अस्य सुखान्तता सम्पन्ना अस्ति। बहुत्र विषयस्य मूलकथायाः परिवर्धनमपि कृतं। यत् तत्र अनुचितं लोके नायकस्य रसस्य च तत् सर्वं परित्याज्यम् इति तत्र काव्यशास्त्रकारैरेव उक्तमस्ति। यदि कथानकस्य अनुचितं किमपि भवति तत् भारतीयदृष्टिरीत्या यद्यत् आवश्यकं तदत्र संस्थाप्य इदं नाटकं रचितमस्ति। मूलकथानकं येन पठितमस्ति सः एव एवं ज्ञातुं शक्नोति यत् इदं
कुतः गृहीतमस्ति इयम् अस्माकं परम्परा अस्ति। यथा कालिदासेन महाभारतात् स्वीकृतम्, अन्यैः अन्यस्माद् रामायणात् स्वीकृतं, तदेव अस्माभिः तस्मात् स्वीकृतं, परन्तु आवश्यकपरिवर्तनेन सह स्वीकृतमस्ति। बहुशः धन्यवादः महोदय। मन्ये एवं विधानि नाटकानि यानि सन्ति तानि नाम संस्कृतप्रियाणि नाम नाटकानि नाम संस्कृतप्रियत्वं यत्र भवेत् तेषु ग्रन्थेषु सर्वत्र संस्कृतानुरागिणां गतिः स्यात्, तत्र मूर्धन्यस्थानं भजेत इति अहं कामये। तावत् अत्र अहं दृश्याङ्कनकारेण ललितेन सह नारायणदत्तमिश्रः DD न्यूज़ इत्येतदर्थम्। अद्य विश्वरिक्थदिवसः आचर्यमाणः अस्ति। प्रतिवर्षम् एप्रिल् मासस्य विश्वरिक्थदिवसः 18 दिनाङ्के परिपाल्यते। विश्वस्मारकदिवसत्वेन समारब्धस्य एतस्य दिवसस्य नाम यूनेस्को इत्याख्येन संस्थानेन विश्वरिक्थदिवसत्वेन परिवर्तितम् आसीत्। एतस्य दिवसायोजनस्य मुख्यमुद्देश्यं सम्पूर्णे अपि विश्वे मानवसभ्यता सम्बद्धम् ऐतिहासिक-सांस्कृतिकस्थलानां महत्त्वख्यापनं, तदीयास्तित्वस्य सम्भावितसमस्याः प्रति अथ रिक्थानां संरक्षणं प्रति जागरूकतावर्धनम् अस्ति। संयुक्तराज्यामेरिकादेशस्य राष्ट्रपतिः डोनाल्ड ट्रम्प इत्येषः अथ इटली देशस्य प्रधानमन्त्रिपदासीना जियोर्जिया मेलोनी इत्येषा संयुक्तराज्यामेरिका यूरोप मध्ये सम्भावितवाणिज्यकरसन्धेः आशां प्रकटितवन्तौ। राष्ट्रपतिः तत्र ट्रम्प इत्येषः उक्तवान् यत् एषः निष्पक्षव्यापारसन्धिः अवश्यं भविष्यति। तत्रैव संयुक्तराज्यामेरिकादेशस्य फ्लोरिडा स्टेट यूनिवर्सिटी इत्याख्ये परिसरे गतदिने गोलिकावृष्ट्या भीतिस्थितिः समुत्पन्ना। अधिकारिणाम् अनुसारं तत्र जनद्वयं मृत्युमुपगतम्, अन्ये 5 च व्रणिताः जाताः। तावत् एतस्मिन् गोलिकावृष्टिप्रकरणे संलिप्तः एकः सन्दिग्धः आरक्षिबलेन निगडितः। तत्रैव अद्य विश्वे गुड फ्राइडे इत्याख्यं दिनमपि महता उल्लासेन पूर्वकम् आचर्यमाणम् अस्ति। एतस्मिन् दिने चर्च इत्याख्येषु प्रार्थनास्थलेषु विशिष्टाः प्रार्थनासभाः आयोज्यन्ते। अवधेयं यत् दिनमिदं प्रभोः येशु मसीह इत्येतस्य बलिदानस्मरणे आचर्यते। क्रीडावार्तायां तावत् क्रिकेट प्रतियोगितासु प्रसिद्धे इंडियन प्रीमियर लीग इत्याख्ये समायोजने ह्यः मुम्बै इंडियन्स सनराइजर्स हैदराबाद इत्येतयोः दलयोः मिथः स्पर्धा अभवत्, यत्र मुम्बै इंडियन्स इत्येतद्दलं सनराइजर्स हैदराबाद इत्येतद्दलं चतुस्तोभर सुरक्षापुरस्सरं पराजितवत्। तत्र स्पर्धा क्रीडकरूपं सम्मानं विल जैक्स इत्यसौ समर्जितवान्। एतेन सहैव एतद्वार्ता संस्करणम् अधुना सम्पद्यते। अभिनववार्ताभिः सह पुनः उपस्थास्यामः। तावत् मङ्गलं भूयात्।